ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे
तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं
ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे
तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं
ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे
तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे
तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्यं महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं ऊर्ध्वं हयाननं घोरं दानवान्तिकरं परं येन वक्त्रेण विप्रेन्द्रे तारिकाख्ये महासुरं जघाने शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं